गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। माता पितृभ्यो नमः। श्रीमन्नारायण रामानुजभ्यो नमः। श्रीमते रामानुजाय नमः। ओम नमो వెంకటేశాయ. తుమ్కుంట స్వయంభూ సింహంప శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయంలో ప్రతిరోజు కూడా వేద పఠనంలో భాగంగా ఈరోజు హరి ఓం प्रण इन्दो महे तन ओर्मीं न बिभ्रदर्शसि अभिदेवा अयास्यः मदीजुष्टो धिया हितः सोमो हिन्वेव रावती विप्रस्य धारया कविः अयं देवेषु जागृभिः सुत एति पवित्रा आसोमिनो याति विचर्षिणिः सनः पवस्ववाजयुष्यक्रानश्चारुमध्वरम् बर्हिष्मा आविवासति स नो भगाय वायवे विप्रवीरः सदा वृदः सोमो देवेश्वायमत् स नो अद्य वसुत्तये क्रतुविद्घातु वित्तमः वाजं जेशिश्रवो बृहत् स पवस्वमदायकं नु चक्षादेव वीतये इन्दविन्द्राय पीतये स नो अर्षाविदोत्यं त्वमिन्द्राय तोषसे देवान् सखिभ्यः आवरम् उत त्वामरुणं वयं गोविरग्न्यो मदायकं विनोराये दुरोवृदिः अच्युपवित्रमक्रमिद्वाजीदूरम् वाजीदुरं नयामने इन्दुर्देवेषु पच्यते समी सखायो अस्वरन्वने क्रीलन्तमत्यविम् इन्दुं नामानोषदा तया पवस्वधारया यया पितो विचक्षसे इन्दो स्तोत्रेषु वीर्यम् ॐ शान्ति शान्ति शान्तिः।